जीवन में एक बार भी यह धन प्राप्ति लक्ष्मी मंत्र सुन लिया तो गरीबी हमेशा दूर रहेगी और करोड़ों का धन दौलत रोज आपके पास आएगा। क्योंकि इस मंत्र के प्रभाव से राजलक्ष्मी स्वयं आपके घर में हमेशा के लिए विराजमान होकर दरिद्रता को सदैव दूर रखकर आपका जीवन अपार धन दौलत से परिपूर्ण रखेंगी। भक्तों, यह मंत्र केवल धन प्राप्ति का मंत्र नहीं है, बल्कि यह संपूर्ण सौभाग्य की कुंजी माना जाता है। इस मंत्र के हर शब्द में कांति, पुण्य, समृद्धि और सौंदर्य की देवी का आशीर्वाद छिपी है। जब यह मंत्र गूंजता है तब पूरे ब्रह्मांड से लक्ष्मी की कृपा आपके जीवन में उतर आती है। भक्तों, अगर आप जीवन भर गरीबी और आर्थिक तंगी से मुक्त रहने और अपार धन दौलत रोज दिन प्राप्त होने की कामना करते हैं तो आप अपनी चिंता को त्याग कर सही कर्म करते रहें और नित्य दिन जब भी आपको समय मिले माता लक्ष्मी का ध्यान करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने। माता लक्ष्मी आपको जीवन भर सभी सुखों से परिपूर्ण रखेंगी और गरीबी आपसे कोसों दूर रहेगी। भक्तों, सच्चे मन और पूरी निष्ठा से पूरा श्रवण करें, आपकी सभी मनोकामनाओं की पूर्ति होने लगेगी। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्य हारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा।
राजलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यहारिणी रमां देहि यशः देहि सर्वसौख्यं च देहि मे। श्रीलक्ष्मी नमस्तेस्तु कान्तिदायिनि पुण्यदे वित्तं देहि वचः देहि सर्वसौभाग्यं देहि मे। ॐ ऐं ह्रीं श्रीं महालक्ष्म्यै सर्वसमृद्धिप्रदायै स्वाहा। अगर आपको यह मंत्र लाभप्रद लगा हो तो मंत्र को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को एक बार जरूर बजा दें, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते रहें। माता लक्ष्मी आपको हमेशा सुखी रखेंगे भक्तों।